भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूर्यसेमहि देवहितं जदायुः शतमिन्न शरदो जन्ति देवा जत्रा न सख्राजरसं तनूनां पुत्रासो जत्र पितरो भवन्ति मानो मध्यारिरिखता युगन्तोः अदितिर्दौ अदितिरम् अन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातम् अदितिर्जनित्वम् द्यौः शान्ति अन्तरिक्षगुं शान्तिः पृथिवी शान्ति आपः शान्ति ओषधयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्मा शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधिः हरिः ओम् गणपतये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं रीतं वचमि सत्यं वचमि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात अवपुरस्तात अवच उत्तरातात अवदक्षिणातात अवच ऊर्ध्वातात अवाधरातात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगत् इदं त्वत्तो जायते सर्वं जगदिदं त्वतस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रतयेति त्वं भूमि आपः अनलः अनिलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुवरोम गणादिं पूर्वम् उचार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारः पूर्वं रूपम् अकारो मध्यम रूपम् अनुस्वारस्यान्तरूपम् बिन्दुः उत्तररूपम् नादः सन्धानां संहिता सन्धिः शैषा गणेश विद्या गणकऋषिः निच्छ्रित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशम् अंकुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मुष्कध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं
रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति जो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीरो जो अधीते सा ब्रह्म भूयाय कल्पते सा सर्वविघ्नैर्न बाध्यते सा सर्वतः सुखमेधते सा पंचमहापात कोपपातकात् प्रमुच्यते सायम् अधियानो दिवसकृतं पापं नाशयति प्रातः अधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानः अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षम् अशिष्याय न देयम् जो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं जमकाममधीते तं तमनेन साधयेत अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति चतुर्थया मनस्नं जपति स विद्यावान् भवति इति अथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात न बिभेति कदाचनेति जो दुर्वाङ्कुरेर्यजति स वैश्रवणोपमो भवति जो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति जो मोदक सहस्रेण यजति स वाञ्छित फलमवाप्नोति जह साध्यः समिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासं निधौवा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद भवति य एवं वेदः ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैरुष्टुवागुंसस्तनूं ध्रियसेमहि देवहितं जदायुः ॐ श्रीगणपति अथर्वशीर्षम्।